नमो नमः। मम नाम दिव्यदत्ता मत्। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री सदाशिव परिसरे शिक्षाशास्त्री ख विभागे पठामि। मम विषयः अस्ति शैक्षिक प्रबन्धनस्य संस्थानं निप्पा। निप्पा अर्थात नेशनल इंस्टीट्यूट ऑफ एजुकेशनल प्लानिंग एंड एडमिनिस्ट्रेशन। एषा संस्था नवदेहली अवस्थित अस्य परिचालन MHRD अर्थात मानव संसाधन विकास मंत्रालयः द्वारा परिचालिता भवति। अस्य संस्थायाः सूचना कार्यकारी 1962 तमे अभवत्। 2006 तमे निपा द्वारा एक प्रतिवेदन प्रसिद्ध। इदानीं निपा परिवर्तनं भूत्वा नुपा परिवर्तनम् अभवत्। नेशनल यूनिवर्सिटी ऑफ एजुकेशनल प्लानिंग एंड एडमिनिस्ट्रेशन अस्य संस्थायाः प्रमुख कार्याणि। राष्ट्रीय शैक्षिक प्रणाली अस्य संस्थायाः प्रमुख स्थानम् अस्ति। अस्मिन् देशे एक उच्चस्तरीय संगठनं भवति। शिक्षा योजना प्रशासन क्षेत्रे व्यापकरूपेण प्रशिक्षणं कार्यं कर्तुं शक्यते। संस्थानस्य प्रमुख कार्याणि शैक्षिक योजना प्रशासन क्षेत्रे प्रशिक्षणस्य व्यवस्था येन प्रशासकेषु क्षमतानां विकास कर्तुं शक्यते। शैक्षिक योजना प्रशासन क्षेत्रे अनुसंधान कार्याणां व्यावहारिकता ज्ञानविधौ च समन्वय स्थापनं कर्तुं शक्यते। योजना प्रशासन क्षेत्रे नूतन प्रचारः प्रसारः च। शिक्षा योजना प्रशासन क्षेत्रे केन्द्र राज्य सर्वकारेभ्यः परामर्शः दानम्। अंतर्राष्ट्रीय स्तरे अन्य देशैः सह सम्बन्ध स्थापनम्। अस्य संस्थानं लक्ष्यं सर्वकारीय संस्थानम् असर्वकारीय संस्थानम्। सर्वकारीय संस्थानानि मध्ये UGC, NCTE, MHRD, NCERT, CBSE इत्यादि। असर्वकारीय संस्थानम् IIT, IT इत्यादि। सर्वकारीय संस्था मध्ये UGC एक योजना अस्ति अर्थात यूनिवर्सिटी ग्रांट्स कमिशनर विश्वविद्यालय अनुदान आयोगः भवति। 1956 तमे अभवत्। अस्य आदर्शवाक्यः ज्ञान विज्ञानं विमुक्तये। अस्य प्रमुख कार्यालयः अस्ति न्यू दिल्ली। अस्य संस्थायाः संस्थापकः मौलाना आजाद एवं अध्यक्षः विनोद जोशी। अस्य संस्थायाः प्रमुख कार्यम् उच्चशिक्षायाः समन्वय निर्धारण निर्वाह च कर्तुं शक्यते। विश्वविद्यालय महाविद्यालय च धनं वितरणम्। उच्चशिक्षाया नीति कार्यक्रमं च विकसयितुं शक्यते। भारतवर्षे उच्चशिक्षाक्षेत्रे UGC महत्वपूर्ण भूमिका अस्ति। अन्य एक योजना NCERT शिक्षा व्यवस्था अस्ति अर्थात नेशनल काउंसिल ऑफ एजुकेशनल रिसर्च एंड ट्रेनिंग। अस्य अर्थः भवति राष्ट्रीय शैक्षिक अनुसंधान प्रशिक्षण परिषदः। NCERT 1961 तमे न्यू दिल्ली मध्ये अवस्थित। अस्य आदर्शवाक्यः विद्ये अमृते श्रुतम्। वर्तमान अध्यक्षः दिनेश प्रसादः भवति। NCERT मध्ये प्रमुख कार्याणि क्षेत्रे शोधकार्यं कर्तुं शक्यते। पाठ्यपुस्तकानि पुस्तकसामग्री शैक्षिक सामग्री च प्रकाशयितुं। शिक्षकाणां कृते प्रशिक्षणकार्य क्रमाणां विभिन्न आयोजनं व्यवस्था अस्ति। अस्य संस्थायाः मध्ये उच्चशिक्षाक्षेत्रे महत्वपूर्ण स्थानम् अस्ति। इति मम विषयः समाप्तम्। जयतु संस्कृतं जयतु भारतम्। नमो नमः।